ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಆದಿತ್ಯವಾರದ ದಿನದಂದು ಶ್ರೀರಾಮದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಸೀತಾರಾಮದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಹನುಮಂತ ದೇವರೇ ಹೇಳಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು 48 ದಿನಗಳ ಕಾಲ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಯೋಚಿಸಿದಕ್ಕಿಂತ ಹೆಚ್ಚು ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಸಕಲ ಸಾಂಸಾರಿಕ ಸುಖ ದೊರೆಯುತ್ತದೆ, ಅಪಾರ ಪುಣ್ಯ ಫಲ ಲಭಿಸುತ್ತದೆ. ಕೋಪ ಅಂದರೆ ಕ್ರೋಧ ನಾಶವಾಗಿ ಶಾಂತಿಯು ಮನೆ ಮಾಡುತ್ತದೆ, ಸದ್ಗುಣ ದೊರೆಯುತ್ತದೆ, ಪಾಪಗಳು ಶಾಶ್ವತವಾಗಿ ನಾಶವಾಗುತ್ತವೆ, ಮಹಾಸಂಕಟವೂ ಕೂಡ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿನ ಕಿರಿಕಿರಿಗಳು ದೂರವಾಗುತ್ತದೆ. 48 ದಿನಗಳ ಕಾಲ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವವರು ಪ್ರತಿದಿನ ಸ್ನಾನ ಮಾಡಿದ ನಂತರ ದೇವರ ಕೋಣೆಯ ಎದುರು ಸ್ವಚ್ಛ ಬಟ್ಟೆಯ ಮೇಲೆ ಕೂತು ಮಂತ್ರವನ್ನು ಜಪಿಸಿ ಅಥವಾ ಕೇಳಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಶ್ರೀ ಸೀತಾರಾಮ ದೇವರನ್ನು ನೆನಪಿಸಿಕೊಳ್ಳಿ. ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಸಕಲಾರ್ಥ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ. ಅಂದರೆ ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ಸಿಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶ್ರೀ ವೆಂಕಟೇಶ ದೇವರು ನೆಲೆಸಿರುವ ಬೆಟ್ಟದ ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ವೆಂಕಟಾದ್ರಿ ಬೆಟ್ಟ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎ.ಎನ್. ರಂಗಯ್ಯ. ರಂಗಯ್ಯ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶ್ರೀರಾಮ ದೇವರಿಗೆ ಎಷ್ಟು ಪತ್ನಿಯರಿದ್ದಾರೆ? ಎ 1, ಬಿ 2, ಸಿ 3, ಡಿ 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಹನುಮತ್ಕೃತ ಶ್ರೀ ಸೀತಾರಾಮ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಸೀತಾರಾಮಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿ ಸ್ಟ್ಯಾಂಡ್ ಅನ್ನು ಖರೀದಿಸಬಹುದು. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. ಪುತ್ರಂ ದಶರಥಸ್ಯಾದ್ಯಂ ಪುತ್ರಿಂ ಜನಕಭೂಪತೇಃ ಅನೇನ ಸ್ತೌತಿ ಯಃ ಸ್ತುತ್ಯಂ ರಾಮಂ ಸೀತಾಂ ಚ ಭಕ್ತಿತಃ ತಸ್ಯ ತೌ ತನುತಾಂ ಪುಣ್ಯಾಃ ಸಂಪದಃ ಸಕಲಾರ್ಥದಾಃ. पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः।